श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीरामोदन्तम् अथ बालकाण्डः। श्रीपतिं प्रणिपत्याहं श्रीवत्साङ्कितवक्षसं श्रीरामोदन्तमाख्यास्ये श्रीवाल्मीकिप्रकीर्तितं। पुरा विश्ववसः पुत्रो रावणो नाम राक्षसः आसीदस्यानुजौ चास्तां कुम्भकर्णविभीषणौ। ते तु तीव्रेण तपसा प्रत्यक्षीकृत्य वेदसं वव्रिरे च वरानिष्ठा नस्मादाश्रितवत्सलात्। रावणो मानुषा धन्यैरवध्यत्वं तथानुजः निर्देवत्वेच्छया निद्रां कुम्भकर्णो वृणीत च। विभीषणो विष्णुभक्तिं बव्रे सत्त्वगुणान्वितः तेभ्य एतान् वरान् दत्त्वा तत्रैवान्तर्ददे प्रभुः। रावणस्तु ततो गत्वा रणे जित्वा धनाधिपं लङ्कापुरीं पुष्पकं च हत्वा तत्रावसत्सुखं। यातु दानास्ततः सर्वे रसातलनिवासिनः दशाननं समाश्रित्य लङ्कां च सुखमावसन्। मन्दोदरीं मयसुतां परिणीय दशाननः तस्यामुत्पादयामास मेघनादाह्यवं सुतं। रसां रसातलं चैव विजित्य स तु रावणः लोकानाक्रमयन् सर्वान् जहार च विलासिनीः। दूषयन् वैदिकं कर्म द्विजानर्दयति स्म सः आत्मजेन ततो युद्धे वासवं चाप्यपीडयत्। तदीयतरुरत्राणि पुनरानाप्य किङ्करैः स्थापयित्वा तु लङ्कायामवसद्य चिराय सः। ततस्तस्मिन्नवसरे विद्यातारं दिवोकसः उपगम्योचिरे सर्वं रावणस्य विचेष्टितं। तदा कर्ण्यसुरैः साकं प्राप्य दुग्धो ददेस्तटं तुष्टावच ऋषिकेशं विधाता विविधैः स्तवैः। आविर्भूयात दैत्यारिः प्रपच्च च पितामहं किमर्थमागतोऽसि त्वं साकं देवगणैरिति। ततो दशाननात् पीडामजस्तस्मै न्यवेदयत्। त्वयुच्युत्वोवाच दातरं हर्षयन् विष्टरश्रवः अलं भयेनात्मयोने गच्छ देवगणैः सह। अहं दाशरथिर्भूत्वा हनिष्यामि दशाननम्। आत्मांश्चैश्च सुराः सर्वे भूमौ वानररूपिणः जायेरन् मम साहाय्यं कर्तुं रावणनिग्रहे। एवमुक्त्वा विद्यातारं तत्रैवान्तर्ददे प्रभुः। पद्मयोनिस्तु गीर्वाणैः समं प्रायात् प्रहृष्टदीः। अजीजनत् ततः शक्रो वालिनं नाम वानरं सुग्रीवमपि मार्ताण्डो हनुमन्तं च मारुतः। पुरैव जनयामास जाम्बवन्तं च पद्मजः एवमन्ये च विबुधाः कपि न जनयन् बहून्। ततो वानरसङ्घानां वाली परिवृढोऽभवत् अमीभिरखिलैः साकं किष्किन्धामध्युवास च। आसीद्दशरथो नाम सूर्यवंशेत पार्थिवः भार्यास्त्रिशोऽपि लब्ध्वासौ तासु लेभेन सन्ततिं। ततः सुमन्त्रवचनादुष्य शृङ्गं स भूपतिः आनीय पुत्रकामेष्टिमारेपे सुपुरोहितः। अताग्रे रुतितः कश्चित् गृहीत्वा पायसं चरुम् एतत् प्रशय पत्नी स्वमित्युक्त्वा दातृपायसः। तद्गृहीत्वा तदैवासौ पत्नीः पाशयदुत्सकः ताश्च तत्प्रशानादेव नृपाद्रर्भ्रमधारयन्। पूर्णे कालेत कौसल्या सज्जनाभोजभास्करम् अजीजनद्रामचन्द्रं कैकेयी भरतं तथा। ततो लक्ष्मणशत्रुघ्नौ सुमित्राजीजनत्सुतौ अकारयत्पिता तेषां जातकर्मादिकं द्विजैः। ततो ववृधिरेण्योऽयं स्निग्धाश्चत्वार एव ते सकलासु च विद्यासु नैपुण्यमभिलेभिरे। ततः कदाचिदागत्य विश्वामित्रो महामुनिः ययाचे यज्ञरक्षार्थं रामं शक्तिधरोपमं। वसिष्ठवचनाद् रामं लक्ष्मणेन समन्वितं कृच्छेन नृपतिस्तस्य कौशिकस्य करे ददौ। तौ गृहीत्वा ततो गच्छन्
बलामतिबलां तथा अस्राणि च समग्राणि ताभ्यामुपदिदेश सः गच्छन् सहानुजो रामः कौशिकेन प्रचोदितः ताटकामवदीद्वां लोकपीडनतत्परां ततः सिद्धाश्रमं प्राप्य कौशिकः सह राघवः अध्वरं च समारेभे राक्षसाः च समागमन् राघवस्तु ततोऽस्रेण क्षिप्त्वा मारीचमर्णवे सुबाहुप्रमुखान् हत्वा यज्ञं चापालयन् मुनेः कौशिकेन ततो रामो नीयमानः सहानुजः अहल्याशापनिर्मोक्षं कृत्वा सम्प्राप मैथिलं जनकेनार्चितो रामः कौशिकेन प्रचोदितः सीतानिमित्तमानीतं बभञ्च धनुरैश्वरं ततो दशरथं दूतैरानाप्य मिथिलाधिपः रामादिभ्यस्ततस्तेभ्यः सीताद्याः कन्यका ददौ ततो गुरुनियोगेन कृतोद्वाह सहानुजः राघवो निर्ययौ तेन जनकेनोरुमानितः तदा कर्ण्यधनुर्भङ्गमायान्तं रोषभीषणं विजित्य भार्गवं राममयोध्यां प्राप राघवः ततः सर्वजनानन्दं कुर्वाणश्चेष्टितैः स्वकैः तामदुवास काकुत्स्थः सीतया सहितः सुखम् इति श्रीरामोदन्ते बालकाण्डः समाप्तः। अयोध्याकाण्डः। एतस्मिन्नन्तरे गेहं मातुलस्य युधाजितः प्रययो भरतः प्रीतः शत्रुघ्नेन समन्वितः ततः प्रकृतिभिः साकं मन्त्रयित्वा स भूपतिः अभिषेकाय रामस्य समारेभे मुदान्वितः कैकेय्ये तु महीपालं मन्तरा दूषिताशया वरद्वयं पुरा दत्तं ययाचे सत्यसङ्गरं वनवासाय रामस्य राज्याप्यै भरतस्य च तस्या वरद्वयं कुञ्चमनुजज्ञे महीपतिः रामं तदैव कैकेयी वनवासाय चादिशत् अनुज्ञाप्य गुरून् सर्वान् निर्ययौ च वनाय सः दृष्ट्वां तं निर्गतं सीता लक्ष्मणश्चानुजग्मतुः संत्यज्य स्वगृहान् सर्वे पौराश्चानुययुर्धृतं वञ्चयित्वा कृशान् पौरान् निद्रानान्निशि राघवः वाक्यमानं सुमन्त्रेण रथमारुह्य चागमत् शृङ्गिबेरपुरं गत्वा गङ्गाकुलेत राघवः गुहेन सत्कृतस्तत्र निशामेकामुवास च सारथिं सन्निमन्त्र्यासौ सीतालक्ष्मणसंयुतः गुहेनानीतया नावा सन्ततार च जाह्नवीं भरद्वाजमुनिं प्राप्य तं नत्वा तेन सत्कृतः राघवस्तस्य निर्देशा चित्रकूटे वसत् सुखम् अयोध्यां तु ततो गत्वा सुमन्त्रतः शोकविह्नलः राज्ञे न्यवेदयत्सर्वं राघवस्य विचेष्टितं तदा कन्यासुमन्त्रोक्तं राजा दुःखविमूढधीः राम रामेति विलपं देहं त्यक्त्वा दिवं ययौ मन्त्रिणस्तु वसिष्ठोक्त्या देहं संरक्ष्य भूपतेः दूतैरानाययामासुः भरतं मातुलालयात् भरतस्तु मृतं श्रुत्वा पितरं कैकेयी गिरा संस्कारादिचकारस्य यथाविधि सहानुजः आमात्यैश्चोद्यमानोऽपि राज्याय भरतस्तदा वनायैव ययौ राममानेतु नागरैः सह स गत्वा चित्रकूटस्थं रामं चीरजटाधरं ययाचे रक्षितुं राज्यं वसिष्ठादैर्द्विजैः सह चतुर्दश समानीत्वा पुनरैप्स्याम्यहं पुरीम् इत्युक्त्वा पादुके दत्त्वा तं रामः प्रत्ययापयत् गृहीत्वा पादुके तस्मात् भरतो दीनमानसः नन्दिग्रामे स्थितस्थाभ्यां ररक्षस वसुन्धरां राघवस्तु गिरेस्तस्मात् गत्वा त्रिं समवन्दतः तत्पत्री तु तदा सीतां भूषणैः स्वैरभूषयत् उषित्वा तु निशां मेकामाश्रमे तस्य राघवः विवेशदण्डकारण्यं सीतालक्ष्मणसंयुतः इति श्रीरामोदन्ते अयोध्याकाण्डः समाप्तः। अथ आरण्यकाण्डः। व्रजन्वनेन काकुत्स्थो विरादं विधिचोदितं सदा राणुजमात्मानं हरन्तमवदीत् तदा
शरभङ्गाश्रमं प्राप्य स्वर्गतिं तस्य वीक्ष्य सः प्रतिजज्ञे राक्षसानां वधं मुनिभिरर्थितः। तस्मात् गत्वा सुतीक्ष्णं च प्रणम्यानेन पूजितः अगस्त्यस्याश्रमं प्राप्य तं ननाम रघुत्तमः। रामाय वैष्णवं चापमैन्द्रं तूणीयुगं तथा ब्राह्मं चास्रं च खड्गं च प्रददौ कुम्भसम्भवः। ततः स गच्छन् काकुत्स्थः समागम्य जटायुषं वैदेह्याः पालनायनं श्रद्धते पितृवल्लभं। ततः पञ्चवटीं प्राप्य तत्र लक्ष्मणनिर्मितां पर्णशालामध्युवास सीतया सहितः सुखं। तत्राभ्येत्यैकदा रामं वव्रे शूर्पणखाभिका तन्निरस्ता लक्ष्मणं च वव्रे सोऽपि निराकरोत्। राममेव ततो वव्रे कामार्ता कामसन्निभं पुनश्च धिक्कृता तेन सीतामभ्यद्रवदृशा। लक्ष्मणेन तथा रोषात् कृतश्रवणनासिका सा तु गत्वा जनस्थानं करायैतनन्यवेदयत्। तदा कर्ण्यकरः क्रुद्धो राघवं हन्तुमाययौ दूषणत्रिशिरो मुख्यैर्यातु दानैः समन्वितः। तत्क्षणं लक्ष्मणे सीतां निधाय रघुनन्दनः करं सहानुगं सङ्ख्ये जगान लघुविक्रमः। ततः शूर्पणखा गत्वा लङ्कां शोकसमन्विता न्यवेदयद्रावणाय वृत्तान्तं सर्वमादितः। तच्छ्रुत्वा रावणः सीतां हर्तुं कृतमधिस्तदा मारीचस्याश्रमं प्राप्य साहाय्ये तमचोदयत्। सोऽपि स्वर्णमृगो भूत्वा सीतायाः प्रमुखे चरत्। सा तु तं मृगमाहुर्तं भर्तारं समयाचत। नियुज्य लक्ष्मणं सीतां रक्षितुं रघुनन्दनः अन्वगच्छन् मृगं तूर्णं द्रवन्तं काननान्तरे। विव्याध च मृगं रामः स निजं रूपमास्थितः। हा सीते लक्ष्मणत्येवं रुदन् प्राणान् समत्यजत्। एतदा कर्ण्यवैदेह्या लक्ष्मणश्चोदितो वृषं तद्रक्षां देवताः प्राप्य प्रययो राघवान्तिकं। तदन्तरं समासाद्य रावणो यतिरूपधृत् सीतां गृहीत्वा प्रययौ गगनेन मुदान्वितः। ततो जटायुरालोक्य नीयमानां तु जानकीं प्राहरद्रावणं प्राप्य तुण्डपक्षनखैर्वृषं चित्वैनं चन्द्रहासेन पातयित्वा च भूतले गृहीत्वा रावणः सीतां प्राविशन्निजमन्दिरम् अशोकवनिकामध्ये संस्थाप्य जनकात्मजां रावणो रक्षितुं चैनां नियुयोज निशाचरीः। हत्वा रामस्तु मारीच मागच्छत्रनुजेरितं वार्तामाकर्ण्य दुःखार्तः पर्णशालामुपागमत्। अदृष्ट्वा तत्र वैदेहीं विचिन्त्वानो वनान्तरे सहानुजो गृक्रराजं छिन्नपक्षं ददर्श सः। तेनोक्तां जानकी वार्तां श्रुत्वा पश्चान्मृतं च तं दग्ध्वा सहानुजो रामश्चक्रे तस्योदकक्रियाम्। आत्मानो विभवं पश्चात् कुर्वतीं पतिलक्ष्मणः अयोमुखी चकाराशु कृतश्रवणनासिकां। गृहीतौ तौ कबन्धेन भुजौ तस्य न्यकृन्ततां। ततस्तु याचितौ तेन तद्देहं देहतुश्चतौ। स तु दिव्याकृतिर्भूत्वा रामं सीतोपलब्धये सुग्रीवमृष्यमूकस्थं याहेत्युक्त्वा दिवं ययौ। ततः प्रीतो रघुश्रेष्ठः शबर्याश्रममभ्ययात्। तया विपूजितः पश्चात् पम्पां प्राप स लक्ष्मणः। इति श्रीरामोदान्ते आरण्यकाण्डः समाप्तः। अथ किष्किन्धाकाण्डः। हनुमानत सुग्रीवनिर्दिष्टो रामलक्ष्मणौ प्राप्य श्रुत्वा तु वृत्तान्तं तेन तौ समयोजयत्। ततो रामस्य वृत्तान्तं सुग्रीवाय निवेद्य सः सख्यं च कारयामास तयोः पावकसन्निधौ। प्रतिजज्ञे तदा रामो हनिष्यामीति बालिनं दर्शयिष्यामि वैदेहीमित्ययन् येन च संश्रुतं। सुग्रीवेनाथ रामाय भ्रातृवैरस्य कारणं निवेदितमशेषं च बलाधिक्यं च तस्य तत्क्षणं दन्दुभेः कार्यं सुग्रीवेन प्रदर्शितं सुदूरं प्रेषयामास पादाङ्गुष्ठेन राघवः। पुनश्च दर्शितांस्तेन सालान् सप्त रघुत्तमः बाणेन
रामेणैकेन चिच्छेद सार्धं शङ्खया किष्किन्धां प्राप्य सुग्रीवस्ततो रामसमन्वितः जगर्जातीव संहष्टः कोपयन् वानराधिपं वाली निष्क्रम्य सुग्रीवं समरे पीडयत् भृशं सोऽपि संबग्र सर्वाङ्गः पाद्रवद्राघवान्तिकं कृतश्चिन्नस्तु रामेण पुनरेव स वालिनं रणायाह्यवत क्षिप्रं तस्थौ रामस्तिरोहितः हेममाली ततो वाली तारयाभिहितं हितं निरस्य कुपितो भात्रा रणं चक्रे सुदारुणं बाणेन वालिनं रामो विदत्वा भूमौ न्यपातयत् सोऽपि राम इति ज्ञात्वा देहं त्यक्त्वा दिवं ययौ पश्चात्तपन्तं सुग्रीवं समाश्रास्य रघुत्तमः वानराणामधिपतिं चकाराश्रितवत्सलः ततो माल्यवतः पृष्ठे रामो लक्ष्मणसंयुतः उवास चतुरो मासान् सीताविरह दुःखितः अथ रामस्य निर्देशा लक्ष्मणो वानराधिपम् आनयत् प्लवगैः सार्धं हनुमत्प्रमुखैर्गिरिं सुग्रीवो राघवं दृष्ट्वा वचनात् तस्य वानरान् न्ययुङ्क्त सीतामन्वेष्टुमाशासु चतुसृष्वपि ततो हनुमतः पाणौ ददौ रामोऽङ्गुलीयकं विश्वासाय तु वैदेह्यास्त गृहीत्वा च निर्ययौ ततो हनुमत्प्रमुखा वानरा दक्षिणां दिशं गत्वा सीतां विचिन्वन्तः पर्वतं विन्ध्यमाप्नुवन् समयातिक्रमा तत्र चक्रुः प्रायोपवेशनं तेऽत्र सम्पातिना प्रोक्तां सीतावार्ता च शुश्रुवः ततः प्रापुरुद्धन् वन्तमङ्गाद्याः प्लवङ्गमाः तं विलङ्घयितुं तेषां न कश्चिद्भवत क्षमः स्वप्रभाव प्रशंसाभिस्तदा जाम्बव दुक्तिभिः संवर्धितो महेन्द्राद्रि मारुरोहानि लात्मजः इति रामोदन्ते किष्किन्धाकाण्डः समाप्तः। अथ सुन्दरकाण्डः। अभिवाद्यात सकलानमरान् पवनात्मजः पुप्लुवे च गिरेस्तस्माद्विलङ्घयितुमर्णवं स समुल्लङ्घ मैनाकं सुरसामाब्धिवाद्य च निहत्य सिंहिकां नीत्या पारं प्राप महोदधेः लङ्कादिदेवतां जित्वा तां प्रविशन् ज्ञानिलात्मजः सीतां विचिन्वन्नद्राक्षी त्रिद्राणं निशिरावनम् अपश्यंस्तत्र वैदेहीं विचिन्वानस्ततस्ततः अशोकवनिकां गत्वा सीतां खिन्नां ददर्श सः पादपं कञ्चिदारुह्य तत्पलाशैः सुसंवृतः आस्ते स्म मारुतिस्तत्र सीतेयमिति तर्कयन् रावणस्तु तदाप्येत्य मैथिलीमदनार्दितः भार्या भव ममैत्येवं बहुधा समयाचत अहं त्वदनुग्रहा न स्यामित्येषा तं निराकरोत् काममन्युपरीतात्मा रावणोत गृहं ययौ गते तु रावणे सीतां प्रलपन्ती स मारुतिः भुक्त्वा रामस्य वृत्तान्तं प्रददौ चाङ्गुलीयकं तत्समाधाय वैदेही विलप्य च भृशं पुनः चूडामणिं ददौ तस्य करे सा मारुतेः प्रियं मा विषादं कृता देवी राघवो रावणं रणे हत्वा त्वं नैष्यतीं येन माश्चास्तस विनिर्ययौ नीतिमांसोऽपि सञ्चिन्त्य भवञ्जोपवनं च यत् अक्षादीनि च रक्षांसि बहूनि समरे वधीत् ततः शक्रजिता युद्धे बद्धः पवननन्दनः प्रतापं रघुनाथस्य रावणाय न्यवेदयत् रक्षोदीपितलाङ्गूलः स तु लङ्कामशेषतः दग्ध्वा सागरमुत्तीर्य वानरान् समुपागमत् स गत्वा वानरैः साकं राघवायात्मना कृतं निवेदयित्वा सकलं ददौ चूडामणिं च तम् इति श्रीरामोदन्ते सुन्दरकाण्डः समाप्तः। अथ युद्धकाण्डः। अथ साङ्ख्यैः कपिगणैः सुग्रीवप्रमुखैः सह निर्ययौ राघवस्तूर्णं
तीरं प्राप महोदधेः तदा विभीषणो भ्रात्रा त्यक्तो राममुपागमत् लङ्काधिपत्येभ्य शिञ्चन्देनं रामोरिमर्दनः उक्तमार्गः समुद्रेण तत्र सेतुं नलेन सह कारयित्वा तेन गत्वा सुवेलं प्राप पर्वतं ततो राघव निर्दिष्टा नीलमुख्याः प्लवङ्गमाः रुदुः सर्वदो लङ्कां रुक्षपाषाणपाणयः रावणस्य नियोगेन निर्गतान् युधि राक्षसान् प्रहस्तप्रमुखान् हत्वा नेदुस्ते सिंहविक्रमाः सुग्रीवश्च हनुमाश्च तथा राघवलक्ष्मणौ राक्षसान् सुबहून् युद्धे जग्नुर्भीमपराक्रमाः रावणिस्तु ततोऽभ्येत्य समरे रामलक्ष्मणौ ननाह नागपाशेन नागारिस्तौ व्यमोचयत् रावणोऽपि ततो युद्धे राघवेन पराजितः कुम्भकर्णं प्रबोध्याशु रामं हन्तु न्ययुक्त च ततो वानरसङ्घाश्च भक्षयन्तं निशाचरं येन्द्रेणास्रेण रामोऽपि निजगानरणे भृशं ततो रावणसन्दिष्टौ देवान्तकणरान्तकौ हनुमदङ्गदाभ्यां तु निहतौ रणमूर्धनि अतातिकायमायान्तं रथमारुह्य वाहिनम् अर्दयन्तं महाकायं लक्ष्मणश्चावधीचरैः ततो रावणसन्दिष्टः शक्रजिद्राघवौ रणे ब्रह्मास्त्रेण च तौ बद्ध्वा वानराश्चावधीचरैः अथ जाम्बवतो वाक्याद् गत्वा चौषधिपर्वतं मारुतिश्चौपदीस्तत्र दृष्ट्वा कोपं चकार सः भूधरं तं समुत्पाट्य गृहीत्वा पुनरागतः तासां गन्धेन वै सर्वान् राघवादीन जीवयत् रावणः कपिभिर्दग्धां पुरीं वीक्ष्य रुषान्वितः न्ययुक्तकुम्भकर्णस्य पुत्रौ हन्तुं च राघवो अतार्दयन्तौ तत्सैन्यं वीक्षतौ बलशालिनौ कुम्भं रामो वधीष्वानैर्निर्कुम्भं चात्मजो रवेः ततः करात्मजं तेन रावणेन प्रचोदितं पीडयन्तं कपीन् बाणैर्जगानास्रेण राघवः ततः सन्तप्हृदयो रावणो युद्धदुर्मदं प्रचोदयामास सुतं युद्धे हन्तुं च राघवौ नगरान्निर्ययौ तूर्णमिन्द्राजित् समितिञ्जयः मायासीतां विनिक्षिप्य सर्वेषां मोहनाय वै वानरेष्वपि पश्यस्तु हनुमत्प्रमुखेषु च जगानसीतां खड्गेन शितेन समितिञ्जयः युद्धं त्यक्त्वा ततः सर्वैर्वानरैः स परिवृतः दुःखितो हनुमांस्तत्र यत्र रामो व्रजलगो उपगम्याब्रवीद्रामं हनुमात् निखिलं तदा श्रुत्वा वृत्तान्तमखिलं रामो मोहमवाप सः विभीषणोत सम्प्राप्य दृष्ट्वा रामं च मूर्छितं विषण्णान् वानरान् वाचा सान्त्वयन्निदमब्रवीत् मिथ्याविषादं सन्त्यज्य जगन्नायक हे प्रभो शृणु मे विहितं वाक्यं ज्ञात्वा रावणिमानसं दुरात्मना कृता माया राक्षसेन्द्रसुतेन वै निकुम्भिलायां होमं तु कर्तुं तेनाधुना किल लक्ष्मणं प्रेषयाद्यैव मया सह समन्त्रिणा कृते होमे तत्र रिपुरजेयो भवति ध्रुवम् उवाच रामः सौमित्रीं राक्षसेन्द्रसुतं जहि गच्छेति शीघ्रं सुख्यदा रावणस्यानुजेन सह लक्ष्मणस्तु तदा राममामन्त्र स विभीषणः निकुम्भिलां प्राप तूर्णामिन्द्रजिदत्र वर्तते अदर्शयद् भ्रातृपुत्रं धर्मात्मा च विभीषणः लक्ष्मणो भेदयामास राक्षसाञ्चरसञ्चयैः कृत्वा चिरं तत्र युद्धमैन्द्रेणास्रेण वैरुषा शिरश्चिच्छेद सौमित्री दर्शाननसुतस्य हि स सुतस्य वधं श्रुत्वा रावणः शोककर्षितः नष्टधैर्यो विक्लाङ्गो विललाशाकुलेन्द्रियः निरर्थकं तु मज्जन्म जल्पितं च निरर्थकं येनाहमद्य पश्यामि हतमिन्द्रजितं रणे क्व गतोऽसि हतः शूर मानुषेण पदातिना राज्याद्भ्रष्टेन दीनेन त्यक्त्वा मां पुत्रजीवितम् इन्द्रं जित्वा तु
तु तं बद्ध्वा लङ्कामानीय वै बलात् अकरोस्त्वं प्रतापेन कारागृहनिवासिनं मोचयामास ब्रह्मा त्वां सान्त्वयित्वा मराधिपं तद् कृत्वा कुत्र मां त्यक्त्वा गतोऽद्य सुदुरासदः किं करिष्याम्यहं पुत्र क्व गच्छामि वदाधुना नय मां यत्र गन्तासि तत्र तेन विलम्बनं लोकेषु त्वत्समो नास्ति तादृशस्य पितास्म्यहम् इत्याशया स्थितं पुत्र गर्वितेन मया त्रहि धूम्नाक्षो वज्रदंष्ट्रकुम्भकर्ण प्रतापवान् राक्षसा निहताः सर्वे प्रहस्तप्रमुखा अपि अनादृत्य तु तान् सर्वान् राक्षसान् प्रह्यतानपि अवष्टभ्यं बलं पुत्र सुखेनावस्थितं तव इत्येवं बहुधा तत्र विलाप्य स तु रावणः अन्तर्नियम्य दुःखानि कोपं चक्रे सुदारुणं रतं सूत ममाग्रे त्वं क्षिप्रं कुरु जयेशिनः रामं स लक्ष्मणं हन्तुं निर्गमिष्याम्यहं गृहात् इत्युक्त्वा रथमारुह्य शीघ्रं सारथिवाहितं रामेण स संगम्य युद्धं चक्रे सुदारुणम् ततो मातलिना नीतं रथमेन्द्रसमारुहन् रराज रामो धर्मात्मा हृदयस्थो यथा रविः चकार युद्धं तुमुलं देववृन्दे च पश्यति सीताहरणजात् कोपाद्रामो धर्मभृताम्बरः अथागस्त्यस्य वचनाद्रावणं लोककण्टकं जगान रामो लक्ष्मीवान् ब्राह्मणेनाश्रेण तं रणे मन्दोदरी वधं श्रुत्वा भर्तुः प्रियतरस्य सा विललापरणं गत्वा कुररीव वृषातुरा विभीषणोत्तरामेन सन्दिष्टः सह राक्षसैः चकारदहनं तस्य रावणस्य गतायुषः अथाग्रे वचनात् सीतां रामो सुनिर्मलां सन्दिष्टो देववृन्देश्च जग्राह पितृसन्निधौ तवैव युक्तं कर्मैतत् सर्वलोकभयङ्करं तद्वैदेह्याः कृते राम सा तु लक्ष्मीर्भवान् स्वभुः इत्येवं देवसङ्गैश्च मुनिभिश्चादिपूजितः लक्ष्मणश्च तुषोषात् रामो विश्वासमाययौ विभीषणस्य धर्मात्मा सत्यसन्ध उदारधीः कारयामास लक्ष्मी वाननुजेनाभिषेचनं ततः पुष्पकमारुह्य सह मित्रैर्जगत्पतिः भर्यानुजाभ्यां सहित किष्किन्धां प्राप राघवः किष्किन्धानिलयाः सर्वाः कपीनां योषितः प्रियाः सीता कुतूहलात् पुष्पं विमानं ताः समारुहन् अतः दाशरथिः श्रीमान् भरतं द्रष्टुमिच्छया भरद्वाजाश्रमं प्राप्त तत्र तेन निवारितः भरतस्यान्तिकं रामः प्रेषयामास मारुतिं रामस्य दर्शनाद्वह्निप्रवेशं काङ्क्षतो भृशं तत्र तेन मुनीन्द्रेण सानुजः ससुह्यद्गणः सन्तोषविवशेनाथ रामोऽपि विधिपूजितः रामोत सह संगम्य भरतेनारिघातिना अयोध्यां प्रविशत्तूर्णं मातृभिष्वाभिनन्दितः अथायोध्यानि वासास्ते जनाः सर्वेऽपि तोषिताः अभिगम्य ब्रुवन् रामं धन्या वयमिति ध्रुवम् चातकास्तु घनान् दृष्ट्वा मयूराश्च यथा शिशून् आसाद्य मातरस्तोषं तथा प्रापुर्जना भुवि अथाभिषेकं रामस्य वसिष्ठाद्या मुदान्वितः सहिता मन्त्रिभिश्चर् कुर्व सर्वो वासवं यथा अभिषेकोत्सर्वे सर्वे सुग्रीवाद्याः कपीश्वराः यथार्हं पूजिताश्चासन् स्रग्गन्धाम्बरभूषणैः विशिष्य मुक्ताहारेण सीतया हनुमान् मुदं पूजितश्च तथा लेभे यथा सीतावलोकने सर्वासां वानरीणां च कौसल्यापुत्रवत्सला भूषणैर्भूषयामास वस्त्रचन्दन कुङ्कुमैः रामज्ञयात सर्वेऽपि सुग्रीवादिप्लवङ्गमाः किष्किन्धां लेभिरे कृच्छात् चेराम विरहातुराः अतिभक्तो दीर्घजीवी लङ्का समरसाधकः अनुज्ञातः स रामेण लङ्कां प्रायाद्विभीषणः पितु सिंहासनं प्राप्य भ्रातृभिः सहितो नगः विरराज तथा रामो यथा विष्णु श्रीविष्टये
लक्ष्मणानुमते रामो यौवराज्यं तु दत्तवान् भरताय प्रमेयाय प्राणात् प्रियतराय सह चत्वारस्ते महात्मनः सभार्या रघुसत्तमाः के सतारो यथा चन्द्रस्तथा रेजुः स्वपत्तने इति श्रीरामोदन्ते युद्धकाण्डः समाप्तः। अथ उत्तरकाण्डः राजा पर्यगृहीदेव भार्यां रावणदूषिताम् इत्ययज्ञजनवादेन रामस्त्यायज मैथिलीं तद्विदित्वा वाल्मीकि राणीयैना निजाश्रमम् अन्तर्वत्रीं समाश्वास्य तत्रैवावासयत् सुखं ऋषिभिः प्रार्थितस्यात् राघवस्य नियोगतः शत्रुघ्नो लवनं युद्धे निहत्यैनानपालयत् रामे हेममयीं पत्रीं कृत्वा यज्ञं वितन्वती आनीय ससुतां सीतां तस्मै प्रचेतसो ददौ शङ्कमाना पुनश्चैवं रामेण जनकात्मजा भूम्या प्रार्थितया दत्तं विवरं प्रविवेशस। अथ रामस्य निर्देशात् पौरैः सह वनौकसः निमज्य सरयूतीते देहं त्यक्त्वा दिवं ययुः ततो भरतशत्रुघ्नौ निजं रूपमवापतुः रामोऽपि मानुषं देहं त्यक्त्वा दामा विशत् स्वकं श्रीरामदोन्तमाख्यातमिदं मन्दधिया मया समीक्ष्य निपुणैः सद्भिः संशोध्य परिगुह्यतां यस्तु दशरथिर्भूत्वा रणे हत्वा च रावणं ररक्ष लोकान् वैकुण्ठः स मां रक्षतु चिन्मयः इति श्रीरामोदन्ते उत्तरकाण्डः समाप्तः। श्रीरामोदन्तं समाप्तम्।